प्रणमामि। नारायण। ओम नारायणः परो व्यक्तादण्डमव्यक्तसम्भव अण्डस्यान्तस्ते मे लोकाः सप्तदीपाजमेदिनी। इदानीं कः चतुर्दश अध्याय। चतुर्दश जो बद्ध जीवे भगवद्कृपा आविर्भावः। एवं संसदि चक्रस्थे भ्राम्यमाणे स्वकर्मभिः जीवे दुःखाकुले विष्णोः कृपा काप्युपजायते। स्पष्टम्। कृपाया अनुग्रह शक्तिपातरूपत्वम्। या कृपा भवति अनुग्रह शक्तिः तस्याः स्वरूपं किं? या ही उक्ता पंचमी शक्तिर्विष्णु संकल्प रूपिणी। पंचमी शक्ति सृष्ट्यादीन अपेक्ष पंचमी अनुग्रहात्मिका शक्ति सा कृपा वैष्णवी परा शक्तिपातः सवै विष्णोरागमस्थैर्निगद्यते। विष्णोः कृपा एव किं भवति? शक्तिः शक्तिपातः नाम भगवतः अनुग्राहात्मिकायाः शक्तिः यत् वैष्णवी शक्तिर्या कृपा भवति सा अनुग्राहात्मिका शक्तिरेव कृपा। तो तस्याः प्राप्तिः अनुग्रह इति मन्यते, शक्तिपातः समन्यते। आगमस्थैर्निगद्यते। तत्र आगमेषु तन्त्रसारादौ अस्माभिः अस्य शक्तिपातस्य आणव शाक्त शाम्भव इत्यादि भेदाः और येषां जावान्तर भेदाः तीव्रतम मंद इत्यादि भेदाः अस्माभिरधीताः। कृपा विषयस्य जीवस्य कर्मसाम्य प्राप्तिः। अनेन कृपया किं भवति? जीवस्य कर्मसाम्य प्राप्तिर्भवति। कर्म विधयोः कर्मयोः साम्यता भवति। यावत् कर्मसु वैषम्यं भवति, पुण्यपापयोर्वैषम्यं भवति, तावत् रागप्राप्ते द्वेषप्राप्ते वा प्रवृत्तिर्भवति। सुदर्शनमयात्मना अनुग्रहात्मना शक्त्या स्वीकृतो हि यदा विष्णोः करुणा वर्षरूपया करुणावृष्टिरूपया समीक्षितस्तदा सोऽयं करुणा वर्षरूपया कर्मसाम्यं भजत्येव जीवो विष्णु समीक्षितः। विष्णुना समीक्षितः अनुग्रहीतः जीवः कर्मसाम्यं भजते। कर्मसाम्य नाम उभयोः शुक्ल अकृष्ण उभयविधयोः कर्मयोः साम्यता भवति। शक्तिपातः सवै जीवन मुक्तार संस्कृते। संस्कृते यावत् अतिरिक्त पुण्यः अतिरिक्त पापः तावत् संसारात् संस्कृतेः उत्तरणं न भवति। कर्मणि च समे तत्र तूष्णीं भावमुपागते। अत्र महाभारते अस्य संक्षेपः वर्तते। अपुण्यपुण्यौ परमे यम पुनर्भव निर्भराः शान्ता सन्यासिनो यान्ति तस्मै मोक्षात्मने नमः। सदृष्टान्तं कर्मणाम् उदासीतृत्व उपपादनम्। कर्मणाम् उदासीतृत्वं नाम कर्मभ्यः अतीतत्वम्। यथा हि मूषकापान्ते परिबरहम् उपेयुषि निवृत्तं मोषणोद्योगाः समाशन्त उदासते। ये मूषका चौरा भवन्ति किम्? मुषस्ते ये मूषकाः। हिन्द्यां किं लिखितम्? मुसाफिर होता। जैसे माल टाल लिए हुए किसी धनी मुसाफिर को लुटेरे भयवश लूट सकने में असमर्थ
होने के कारण हम्म जैसे जैसे कुछ करने में असमर्थ रहकर उदासीन हो जाते हैं। हम्म अनुग्रहात्मिकायास्तु शक्ति पातक्षणे तथा उदासते समीभूय कर्मणि ते शुभाशुभे। उस पर भगवान की शुभात अनुग्रह। अशुभात च हम्म, कर्मणि हम्म, शुभाशुभे कर्मणि हम्म, उदासते कदानीं हम्म, शक्तिपातक्षणे यत् हम्म, क्षणं शक्तिपातः भवति तत्क्षणमेव ते हम्म, उदासीनाः भवन्ति। कर्म हम्म, अर्थात् कर्मसु वैषम्यम् उत्तरन्ति। हम्म, कर्मसु वैषम्यमेव हम्म, संस्कृतेः जीवम् उत्तारयति इति पदेन हम्म, व्याख्याताः। मुमुक्षोर्मोक्षोपाय प्राप्ति प्रकारः। हम्म, आदौ शक्तिपातः तु मोक्षोपायः अत्र हम्म, परम्परया प्राप्तम्। मोक्ष उपायः उपायत्वेन हम्म, मोक्ष शक्तिपात समकालिकम् एव कर्मभ्यः हम्म, उभयविधेभ्यः कर्मेभ्यः हम्म, कर्मभिः हम्म, अतीतः भवति उदासते। हम्म, किं कर्म हम्म, कर्मणा तस्य लेपः न भवति। हम्म, तत्पादानन्तरं जन्तुर्युक्तो मोक्षसमीक्षया प्रवर्तमानवैराग्यो विवेकेऽभिनिवेशवान् आगमान् अनुसञ्चिन्त्य गुरून् उपसद्य च लब्धसत्त्वप्रकारैस्तैः प्रबुद्धो बोधपालनः। हम्म, शक्तिपातानन्तरं जन्तुः मोक्षसमीक्षया तस्य मुमुक्षा उद्रिच्यते। हम्म, मोक्षो समीक्षया प्रवर्धमानवैराग्यः हम्म, वैराग्यं विवेकं वैराग्यम् अत्र हम्म, योगशास्त्ररीत्या दृष्टवदनुष्ठाविक विषय तृष्णावशीकारः और वेदांति पक्षे एवमुत्र ऐहिक आमुष्मिकेभ्यः हम्म, भोगेभ्यः वैराग्यं तत्र रागाभावः। विवेके नित्यानित्य वस्तु विवेके अभिनिवेशवान् शक्तिपातानंद तत्र यत् प्रोक्तम् आगमान् अनुसञ्चिन्त्य गुरून् अपि उपसद्य च गुरूपसदनं तदनन्तरं भवति। हम्म, तन्त्रसारे यद् लिखितं तन्त्रसारे आकृष्टः रुद्रशक्तिभिः रुद्रशक्तिभिराकृष्टः स गुरोः सकाशं नीयते जिज्ञासु हम्म, तत् भवति मोक्षसमीक्षया मुमुक्षापि जायते शक्तिपातानन्तरं शक्तिपातः नाम यदानीं शक्तिपाते सति मोक्षे मतिः उत्पद्यते वैराग्यं विवेकं च प्राप्नोति और आगममार्गम् अनुसञ्चित्य तद्विज्ञानं तद्विज्ञानार्थं स गुरुमेवाभिगच्छेत् श्रोत्रिय ब्रह्मनिष्ठं समिधपाणिः लब्धसत्त्वप्रकारैस्तैः प्रबुद्धो बोधपालनः। लब्धसत्त्वप्रकारैः तैः बोधपाल अक्षिण्वन् गुरुसम्बोधं क्षिण्वन् क्लेशादिकानपि विचिन्वन् सर्वतः सारम् उपचिन्वन् परां धियम्। ये गुरूपसदेन गुरुमप्युपसद्य च यत् उक्तं गुरूपसदेनेन किं भविष्यति गुरूम् अपि उपसद्य च पाठान्तरे गुरुमपि उपचर्य च उपचर्य उपचार्य। हम्म, तद्विज्ञानार्थं स गुरुमेवाभिगच्छेत् न अस्य गीतासु किं वर्तते गीतायां वर्तते गीतायां तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया सेवया। उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः। तो अत्र उभयथा उपचर्य गुरु परिप्रश्नम और सेवा सेवा एव उपचारः प्रणिपाते। गुरून् अपि उपचर्य च लब्धसत्त्वप्रकारैः तैः गुरुभ्यः लब्धसत्त्वप्रकारैः प्रबुद्धः भूत्वा बोधपालनः तस्य गुरुणा यत् ज्ञानं दत्तं तस्य पालनं रक्षणार्थं सः उद्यतः भवति। अक्षिण्वन् गुरुसम्बोधे अक्षिण्वत् अक्षिण्वत् गुरुसम्बोध इति अस्य हिन्द्यां किं कीदृशः अनुवादः अक्षर मंत्र। गुरोः यत् सम्बोधः गुरु गुरुणा गुरु यत् उपदिष्टं ज्ञान।
गुरुणा यद् उपदिष्टं तं न क्षिण्वन् अर्थात तस्य रक्षणं कुर्वाणः रक्षणं श्रुतं मे मा प्रहासीः श्रुतं मे गोपाय इत्यादिवत् गुरुणा यत् बोधन दत्तं तं रक्षयन् और क्षिण्वन् केशादिकान् अपि अविद्या काम कर्म विद्या किं होते अविद्या अस्मिता राग द्वेष अभिनिवेशादि क्लेशान् क्षिण्वन् तासाम् एतेषां क्षयः भवति गुरुणा यत् सम्बुद्धं गुरुणा प्रदत्तं ज्ञानं रक्षते विचिन्वन् सर्वतः सारं सर्वतः सर्वेषां त्रिकाण्डाशेष वेदस्य सारं विचिन्वन् उपचिन्वन् और उपचिन्वन् पराम धियं पराम अर्थात परमे परमतत्वे बुद्धिं नियोजयति। एतावता भवति गुरूपसदनात् अनन्तरं तदनन्तरं शक्तिपातानन्तरं यत्पुरा प्रोक्तम् आकृष्टं रुद्रशक्तिभिः गुरोः कुलगुरोः आचार्यस्य सकाशं नीयते तद्भवति दुःखाकुले विष्णोः कृपा कापि उपजायते तत्र कृपाया यत्र विवेक वैराग्य हेतु भूताया कृपा वर्तते यया च कर्म साम्यं प्राप्नोति कर्म साम्यं नाम पुण्ययोः क्षय में भी अथवा एकीकरण पुण्यस्य विक्षयः पापस्य विक्षयः ब्रह्म विद्या पातकानि पुण्यानि च विनाशयति तर्हि एव अस्माभिः आचमनादौ पुण्यं जुहोमि स्वाहा पापं जुहोमि स्वाहा इत्यादिकं हूयते तत्र ये भोगाविलासः तेभ्यः पुण्यं जुहोमि स्वाहा इति न वक्तव्यम् इति वाममार्गे इति पुत्रकदीक्षायां पुण्यं जुहोमि स्वाहा इति न हूयते केवलं पापं जुहोमि स्वाहा इत्येव हूयते समासान्त उदास्यते लब्धसत्त्वप्रकारस्ते इत्यादिभिः विचिन्वन् सर्वतः सारम् उपचिन्वन् परां धियं सांख्ययोग समावेशी सत्कर्म निरतः स्वयं सांख्य योग समावेशी सांख्य योगम समाविश्य सांख्य यत् सांख्यं प्राप्यते किं तत् योगैरपि गम्यते एकं सांख्यं च योगं च यः पश्यति इत्यादि सांख्य योग यो समावेशः इत्यपि अर्थः श्रेष्ठतरः सत्कर्मसु निरतः स्वयं सत्कर्मसु निरतः उग्रव्रतधरः उग्रव्रतः तत्र उग्रव्रतधरः यदि पाशुपते मते दीक्षितः तर्हि उग्रव्रतधरः यदि ज्ञानी वेदांत ज्ञान निश्चलः यदि ज्ञाननिष्ठया स्थितः तर्हि वेदांती श्रोत्रियः तर्हि ज्ञान निश्चलेन ज्ञानेन स्थितः संहतैर्विगृहीतैश्च मार्गैरेभिः सुनिश्चयैः एभ्यः मार्गैः संहतैः अर्थात् मार्गैः सर्वेभ्यः मार्गेभ्यः संहतैः नाम मार्गाणां यत्र ऐकलोल्यं भवति संहतैः विगृहीतैश्च समस्तेभ्यः और व्यस्तेभ्यः मार्गेभ्यः सुनिश्चितैः क्लेशेन महता स्थानं वैष्णवं प्रतिपद्यते महता क्लेशेन अत्र क्लेशेन महता स्थानं वैष्णवं प्रतिपद्यते अत्र किं भवति ऊहा अस्य पदसंगतिः एवं भवति क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तिचेतसाम् यदि अधिकः क्लेशः तर्हि क्लेशः अधिकः तर्हि फलम् अधिकं न वा लोके प्रसिद्धे यत्र बहु आयासः भवति तत्र फलबाहुल्यं यत्र स्वल्पायासः तत्र फलस्य स्वल्पत्वं क्लेशेन महता स्थानं वैष्णवं परिपद्यते महता क्लेशेन अर्थात् तत् एता शक्तिपातम् आरभ्य संस्कृति बंध अनादि बंधने निबद्धः संस्कृति चक्रे दन्द्रम्यमाणः यदानीं कदाचित् विष्णोरनुग्रहः भवति शक्तिपातात्मकः तेन कर्म वैषम्यं भवति कर्मसाम्ये वैषम्यं कर्मसाम्ये सति तत्र गुरूपसदनं भवति गुरुणा उपदिष्टेन ज्ञानेन किं भवति क्लेशादीनां क्षयः भवति गुरु ज्ञानस्य रक्षणं भवति और परतत्वे बुद्धिः नियुज्यते एवं सांख्य योग समावेशी सत्कर्म निरतः स्वयं सत्कर्मसु निरतः उग्रव्रतधरः ज्ञानी इत्यादिभिः महत् क्लेशेन
वैष्णवं स्थानं प्रतिपद्यते। वैष्णव स्थानं ये तो तद् विष्णोः परमं पदं, तद् विष्णोः परमं पदं सदा पश्यन्ति सूरयः दिवीव दिवीव चक्षुरातम् तद्विप्रासो विपन्यौ जाग्रीवांसः समिन्धते। तद्विष्णोः स्थानं जाग्रीवांसः ये विकल्पादि विनिर्मुक्ताः ये विप्राः सन्ति ते समिन्धते विष्णोः परमं पदम्। विपन्यवो विमन्यवो उभयत्र विपन्यवो अपरिग्रहिणः विमन्यवो विजितकामक्रोधादयः तादृशा विप्राः तं विष्णोः परमं स्थानं प्रतिपद्यते प्रतिपद्यन्ते। लब्धज्ञानस्य मोक्षो प्राप्तिः। एवं विधस्य प्राप्तस्य ज्ञानेन प्राप्तस्य ज्ञानस्य मोक्षं फलम्। संप्राप्य ज्ञानभूयस्त्वं निर्मलीकृतचेतनः अनाविलमसंक्लेशं वैष्णवं तद्विषेत् पदम्। एवं मां तत्त्वतो ज्ञात्वा विशते तदनन्तरम् भक्त्या माम् अभिजानाति जानाति यावान् यस्यास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरम् भक्त्या माम् अभिजानाति। अत्र भक्त्या माम् अभिजानाति ज्ञान प्राप्ति रूप अनुग्रह भवति, गुरुपसदनं भवति। यावान् यस्यास्मि तत्त्वतः भगवत् तत्त्वं सर्वात्मा रूपेण जानाति। एवं मां तत्त्वतो ज्ञात्वा तत्त्वतः मां ज्ञात्वा विशते तदनन्तरं तेन समाविष्टः भगवद्रूपेण समाविष्टः भवति। संप्राप्य ज्ञानभूयस्त्वं निर्मलीकृतचेतनः ज्ञानेन किं भवति अन्तःकरणशुद्धिर्भवति। निर्मलीकृतचेतना विकल्पसंस्कारेण एव चैतन्यं निर्मलं भवति। यद्वा आणवादि मलानां शोधनेनैव चैतन्यं निर्मलं भवति। अनाविलं स्वच्छम् असंक्लेशम् अविद्यास्मिता रागद्वेष विनिवेशादि वर्जैः विनिर्मुक्तं तद् वैष्णवं पदं प्रविशेत। तत्र वैष्णवं पदम् अत्र पदस्य प्रवेशः अत्र अभिप्रेतं परमार्थदृष्ट्या। यथा अन्यत्र आगमेषु वैकुण्ठे गत्वा तत्र नित्यकैङ्कर्यं भवति, तत्र तस्य अत्र प्रसङ्गः नास्ति। अधिकारी निरूपणं पठ्यताम्। ध्यातोऽत्रमध्यस्थो मधुसूदनः पायादपाया संसार रूपकूपात्तु न परः। एतावता ये अत्र ये पंक्तिद्वयं सर्वत्र न सन्ति, एकस्मिन्नेव पाण्डुलिप्यां वर्तते। तो ये मन्ये मङ्गलाचरणम् एव तावत्, स्तुतिरेव तावत्। मधुसूदनः धृतात्मभिश्चक्रमध्यस्थो, ये चक्र सुदर्शन यदि एकार त्रियार चतुरार षडार इति क्रमेण सहस्रार पर्यन्तं यत् चक्रम् आसीत् तावत् तस्य मध्ये मधुसूदनं भगवन्तं ध्यातः। यः ध्यातः किं करोति? अपायात् पायात्। अपायः पार्थक्यं भेदः, ध्रुवात् पायात् अस्मान् रक्षेत्, संसारकूपात् पुनः परः। संसारकूपे अपायात् या पातात् अस्मान् रक्षतु इति आशीषः आशीः वर्तते। अधिकारी प्रश्नः। नारद देवदेव नमस्तेऽस्तु वृषकेतन शङ्कर त्वत्प्रसादाच्युतं दिव्यं रहस्यं ज्ञानमुत्तमं प्रश्नशेषं मम ब्रूहि यत्पृष्टोऽसि मया पुरा पुरुषार्था हि ते प्रोक्ताः चत्वारः सकलाश्रयाः के हि तानधिकुर्वन्ति तन्मे विस्तरतो वद इति प्रश्नः। तत्प्रतिवचने प्रथमं तत्र भगनेत्र भित् इति महादेवस्य नाम वर्तते। विष्णोर्णे महादेव असकृत् अस्य आवृत्तिः जाता। भगः भवति ये तत्र सतीदाह प्रसंगे वीरभद्रेण
वीरभद्र अपि भगवता अनुचरैव वीरभद्रेण यत् कृतं तत् शिवेनैव कृतम् इति मन्यते। तत्र भग इति नामधेय अर्यमा इति कश्चित् देवताविशेषः आसीत्, तस्य नेत्रस्फोटनं कृतम्। अतएव भगवतः शिवस्य अभिधानम् एतत् भगनेत्रभित्। द्वित्रिवारं पुरा आगतः, तदानीम् अस्य अर्थः न स्फुरति स्म, इदानीम् अर्थः स्पष्टः। भगनेत्र मात्र चतुर्थाध्याये अथवा द्वितीयाध्याये आसीत् भगनेत्रभित् शिवस्य ऐरबुध्न शिवस्य ऐरबुध्नस्य भगवतः अभिधानम् एतत्। प्रश्नम् तत् प्रतिवचने प्रथमं सात्विकरीति प्रतिपादनम् ऐर्बुद्ध्यः ये हि ते मनो नाम विद्यागर्भाः पुरोदिताः। अच्छा, पुरुषार्थाः हि प्रोक्ताश्चत्वारः सकलाश्रयाः इति यावत्तु प्रश्नशेषं तत्प्रसादात् ये किं रहस्यं ज्ञान प्रश्न पुरुषार्थाः हि ये प्रोक्तश्चत्वारः सकलाश्रया के हि तान् अधिकुर्वन्ति तन्मे विस्तरतो वदः। चतुर्षु पुरुषार्थेषु के अधिकृताः इति मां विस्तृतः वद। ये हि ते मनो नाम विद्यागर्भाः पुरोदिताः ब्राह्मणाः क्षत्रिया वैश्याः शूद्रा इति विभेदिताः मानवास्तत्प्रसूता ये तथा मानवाः मुखबाहुरूपादेभ्यो ब्राह्मणाद्या समुत्थिताः ब्राह्मणाः क्षत्रिया वैश्याः शूद्रा इत्यपि ते स्मृताः द्वितीये ते यथा योगम् अधिकुर्वन्ति तानिमान्। तो ऐर्बुध्न्यः ये के अत्र अधिकृताः पुरुषार्थेषु धर्मार्थ काम मोक्षेषु के अधिकृताः, तो तत्र सर्वादौ ये उपोद्घातः वर्तते। ये हि मनवो नाम विद्यागर्भः पुरोहितः, अष्टौ मनवः यत् प्रोक्ताः चतुर्युगाः मनूनां विद्यागर्भाः, विद्या महत्तत्वस्य महत्तत्वे ये गृहीताः, महत्तत्वस्य गर्भे स्थिता ये पुरा उदिता गताध्यायेषु ते ब्राह्मणा ते मनवः ब्राह्मणा क्षत्रिया वैश्या शूद्रा इति भेदेन चतुर्विधा अभूत्। अत्रस्य पूर्वमपि वर्तते, तत्र अनुरुद्धेन अनुरुद्धस्य मुख बाहु उरु और पादयोः भवति, तत् तस्य अत्र प्रसङ्गः नास्ति। मानवाः तत्प्रसूता ये तथा मानवाः मनोः सम्बन्धिनः मानवाः ते मानवाः मुखबाहुपादेभ्यो ब्राह्मणाद्याः समुत्थिताः ब्राह्मणा क्षत्रिया वैश्या शूद्रा इत्यपि तेषु द्वितीये ते यथा योगम् अधिकुर्वन्ति तान् इमान्। यथा पुरुषसूक्ते वर्तते अस्य ये द्वितीये ये पुरा कथिता पंच सिद्धांता सर्वसम्मता। तो द्वितीये ये षष्ठः अस्य हिन्द्या हिंदिया वे पुरुषार्थ के दो भागों मोक्ष धर्म और अर्थ काम में अपनी योग्यता के अनुसार इस पर अधिकार करते हैं। मोक्ष और धर्म अर्थ और काम द्वितीय ये पुरा कथिता पंच सिद्धांता सर्वसम्मताः मनुसंततिः वैदिकाः अन्ये किमासीत् वैदिकाः स्मार्त सांख्याः योगाः पाशुपताः अन्ये वैष्णवा सात्वत सिद्धान्त सर्वसम्मताः मनुसंततिजास्तत्र सात्वतं त्वधिकुर्वते। ये पंच सिद्धांता सर्वसम्मता ये प्रोक्ता तत्र संततिजानां पांचरात्राधिकारः। तत्र पंच यथा ब्राह्मणादीनां यत् अधिकारः यद् भवति तद्वत् तत्र नास्ति। पांचरात्रे मनुजातानां सर्वेषामेव मानवानाम् अधिकारः। सात्वतं मनुसंततिजा ये सन्ति ते सात्वतं पांचरात्र आगमे सर्वेपि ते अधिकृताः। तेषां तन्निष्ठया भगवत् प्राप्तिः। मनुसंततिजा
अर्थात मनुष्य जाता। अत्र मानवाः इत्यनेन ये केषाञ्चित् मते मानवाः ब्राह्मणादि चातुर्वर्ण्यमेव मानवा इति पदे निर्दिश्यन्ते। केषाञ्चित् पदे भुवि ये केचन मानवाः सन्ति ते सर्वेषां ग्रहणं भवति, ते सर्वे भगवत्प्राप्ति इत्यस्मिन् अधिकृताः। किन्तु मुख्यतस्तु ब्राह्मणा क्षत्रिया वैश्या शूद्रा एव किं भवन्ति, मानवाः तत्प्रसूताः इमे एव मन्यन्ते। यथा निषाद इत्यादि वर्णानां कामधेनुः पुलिन्द्र खश इत्यादीनां व्युत्पत्तिः मानवी व्युत्पत्तिः नास्ति। निषादाः और एतेषां कामधेनोः पुरीषात् उत्पन्नाः केचन यवनाः सर्वे तत् दिव्य प्रसंगे कामधेनोः रोमकूपेभ्यः यवना उत्पन्नाः पुरीषात् निषादाः पुलकशाः पंचजन्य शब्दः अपि वर्तते न तत्र। पंचजन्य पंच तत्र मतान्तरे केवलं त्रैवर्णिकानां चतुर्वर्णानाम् एव अत्र अधिकारः। पांचरात्रे पांचरात्रिरीत्या भगवत प्राप्तौ। और ये मानवाः इति अस्य किं व्योत्पत्तिको अर्थः मनोः अपत्यं पुमान् मनो मानव मानवाः सन्तति। यतो हि सर्वेपि मनुष्य जातयः मानवाः सन्ति, अतएव सर्वेषामेव तत्र भगवत प्राप्तौ अधिकारः। किन्तु पांचरात्र आगमानुसारे पांचरात्र आगमानुसारेण ये तेषां तन्निष्ठया भगवत प्राप्तिः। त्रयोदशविधं कर्म गुणैः संयमिकैर्युतम्। कुर्वाणा पंचकालस्थाः ते यान्ति पुरुषोत्तमम्। त्रयोदशविधं कर्म गुणैः संयमिकैर्युते। त्रयोदशविधं यत् कर्म गुण सांयमिका ये गुणानाम् अभिधानानि सन्ति। कुर्वाणा पंचकालास्ते। किं भवति तेषाम् अभिगमन किं भवति, अभिगमन ईज्या अर्चा स्वाध्याय योगः अध्ययनं योगः। ये पांचकालिकाः सन्ति। पांचकालस्थाः ते यान्ति पुरुषोत्तमं। ते नाम मनुसन्ततिजा मनुष्याणां मनुष्येषु ये उत्पन्ना। गणाः केचन निश्वासात् उत्पन्नाः, केचन तेषां मानव इति पदस्य मुख्यः चातुर्वर्ण्यान्तर्गता संकीर्णा वा संकीर्णापि मानव। तत्र चत्वारि वर्णाः चातुर्वर्ण्यम् 18 उपजातयः सन्ति। 18 संकीर्णाः उपजातयः सन्ति। तान् आहत्य ते मानवाः भवन्ति, मानवसन्तताः। किन्तु ये केवलं अन्येषां तद् बहिर्भूतानां म्लेच्छ आरभिक पारसिक इत्यादीनां पुलेन्द्र हूण खश किरात कंक न्यगरोध कति सन्ति, बहुविधा सन्ति। एतेषां मानवाः एतेषां पांचरात्र आगमरीत्या भगवत्प्राप्तौ अधिकारः नास्ति इति उत्तमः पक्षः। और सामान्यतया तो सर्वेपि मनुष्याणां ये केचन मनुष्यजातयः सन्ति तेषां सर्वेषाम् अधिकारः तन्निष्ठया भगवत्प्राप्तिः। कुर्वाणा पंचकालस्था ते यान्ति पुरुषोत्तमं। पांचकालिकाः भूत्वा ते पुरुषोत्तमं भगवन्तं प्राप्नुवन्ति। ये त्रयोदशविधं कर्म ये अस्य किमस्ति हिन्द्याम् अस्य व्याख्या पठ्यताम्। इसके पहले जो सरसों 5 आए हैं उस सत्व सात्वत शास्त्र पर वे मनु की संततियों से उत्पन्न लोग अधिकार रखते हैं। इस प्रकार समतादि गुणों से युक्त 13 प्रकार के कर्मों को
समतादि गुणों से युक्त 13 पराक्रमों को 5 काल में करते हुए वे मनु संतति से उत्पन्न लोग पुरुषोत्तम को प्राप्त कर लेते हैं। कथम पांचरात्रे अधिकृताः सन्तः पांचरात्र निष्ठया तेषां भगवत् प्राप्तिर्भवति। अतः त्रैवर्णिकानां अपेक्षा वर्तते स्वामीजी जी चरण अत्र त्रयोदश विधं पांचकालिकम् अत्र व्याख्या आवश्यकं वर्तते इति प्रतीयते। तत्र यत्र कुत्र वा अस्ति वा भवन्ति इद्या अभिगमन इच्छा तत्सर्वं आहत्य पुस्तकप्रकाशनम् अपेक्षा स्वाध्याय योगः पंचकालेषु पंच श्री वैष्णवानां विशिष्टाद्वैत मतावलम्बिनां ते पांचकालिकाः इति पदेन अपि निर्दिश्यन्ते। हाँ जी मया शब्दो व्याख्या प्रकाशनम् आवश्यकम् इति ये 20 अध्याय पर्यन्तं योगतन्त्रागम इत्यस्य आचार्यकक्षायाः पाठ्यक्रमे सम्मिलितम् अस्ति। अस्माभिः तावदेव पठनीयम् अध्येयम्। तेषु त्रैवर्णिकानां आश्रम्यम् त्रैवर्णिकानामेव चतुर्षु आश्रमेषु अवस्थानम् विहितं चातुराश्रमं त्रयाणां तत्र नारद ब्रह्मचारी गृहस्थो वा वनस्थो भिक्षुरित्यपि। तत्र पांचरात्र आगमे त्रयाणां ब्राह्मण वैश्य क्षत्रिय विषां चातुराश्रमम् आश्रम्यम् इति विहितम् अस्ति। ये केवलं पांचरात्र आगमे ये पांचरात्र आगमे आगम रीत्या भगवत प्राप्त्यर्थं यतमानाः तेषां कृते। अन्यथा तो साधारणतया ब्राह्मण अग्रजानां ब्राह्मणस्य 4 क्षत्रियस्य 3 वैश्यस्य 2 और शूद्रस्य 1 एव आश्रमः। शूद्रस्य भी एकः आश्रमः गृहस्थाश्रमः अन्यत्र स्मृत्यादौ स्वीकृतम्। तेषां शुश्रूषया शूद्रस्य भगवत्प्राप्तिः तेषां त्रैवर्णिकानां शुश्रूषया भगवत्प्राप्तिः। शूद्रः शुश्रूषया तेषां भगवत् कर्म साधनात् अराग रोषलोभतः सन् शनैर्याति हरेः पदम्। ये पंचकालस्थाः ते त्रैवर्णिकाः पुरुषोत्तमं यान्ति। ये पुरुषोत्तमं यान्ति और अन्ये अराग राग क्रोध राग द्वेष लोभ इत्यादि वर्जिताः शूद्रः अपि भगवत् कर्म साधनात् भगवत् कर्म येषु कर्मेषु शूद्र एभ्यः उपचितं पुष्पाणि स्वीक्रियन्ते न वा? शनैः याति हरेः पदं। शनैः नाम परंपरया। अग्रिमे जन्मनि ब्राह्मणादिषु सवर्णः भूत्वा सवर्णेषु अपि ब्राह्मणाः पांचकालिकाः एवं विधाः क्रमेण शनैः हरेः पदं परमं पदं प्राप्नोति। अन्यतमाश्रमस्थानम् अपि तेषां मोक्षसिद्धिः। सद्ब्रह्मयाजिनस्ते वै शुद्धः स्वाध्याय तत्पराः अनन्ययाजिनो विप्रा आसृष्टेरधिकारिणः माता पितृभ्यां तरुणाः प्राग्बुद्धेः साधुपालिताः आचार्यनय संपन्नाः ते शुश्रूषण तत्पराः सम्यक् सप्तपदार्थज्ञा नियमस्थाः समाहिताः प्रकृतिज्ञान संपन्नाः प्रमाद परिवर्जिताः त्यक्तकामाः सुहृदयः शुचयः संयतेन्द्रियाः सिद्धा नाम महाभागाः समाप्त ज्ञान निश्चयाः धिया समाप्त कर्माणः चरणैरन्विताः शुभैः असमाप्ते समास्थाय चतुर्नामेकमाश्रमं पाञ्चकालिकमच्छिद्रं कुर्वाणाः शतवार्षिकं विवेकजां परां प्राप्य कर्मणोऽन्ते शुभां धियं प्रद्योतमान विज्ञाना
निर्धूत प्राकृतोद्यमाः सहस्रार्चिषमीशानं लक्ष्मीपतिमनाविलं क्षेत्रज्ञं सर्वभूतानां वासुदेवं विशन्ति ते। सद्ब्रह्मयाजिनास्ते वै शुद्धाः ते नाम अन्यतमा आश्रमस्थानाम् सवर्णा त्रैवर्णिकाः ते एवं कुर्वाणाः अनन्ययाजिनो भगवत व्यतिरिक्ताः कस्यापि यागादिकं न कुर्वाणाः अनन्याः विप्राः श्रुताध्ययन संपन्नाः आसृष्टेरधिकारिणः सृष्टिकालम् आरभ्य एतावता यत्तेषां ते अधिकृताः मातृपितृभ्यां तरुणा प्राग्बुद्धे साधुपालिताः यद् मात्रवान् पितृवान् आचार्यवान् पुरुषो वेद मात्रवान् पितृवान् आचार्यवान् पुरुषो वेद। ये बहुत उपनिषत्सु वाक्यं वर्तते कि मातृपितृभ्यां तरुणाः प्राग्बुद्धेः साधुपालिता आचार्य नय संपन्न आचार्य परंपरया ये उपकृताः शुश्रूषण तत्परा आचार्यस्य शुश्रूषणया आचार्यस्य सेवनेन ये ही विद्या अधिगता सम्यक् सप्तपदार्थज्ञा ये न्यायशास्त्रे सप्तपदार्थाः सन्ति भावपदार्थाः सप्तपदार्थज्ञा नियमस्थाः द्विजोचित नियमेषु संलग्नाः समाहिताः एकाग्रचित्ताकाः प्रकृतिज्ञानसम्पन्नाः प्रमादपरिवर्जिताः प्रकृतेः यद् विज्ञानं प्रकृतिविज्ञानम् अन्तःकरणचतुष्टयं ज्ञानेन्द्रियाणि कर्मेन्द्रियाणि तन्मात्रा पंचमहाभूतानि इत्यादि ज्ञानसम्पन्नाः प्रमादपरिवर्जिताः प्रमादः ये ब्रह्मनिष्ठायां यद्वा स्वाध्यायात् इत्यादौ स्वाध्यायान् वा प्रमादः त्यक्तकामाः क्षुद्रकामेषु येषां प्रवृत्तिर्न भवति सुधृतयः धृतिमांसः शुचयः शुद्धा संयतेन्द्रिया करणेन्द्रिय संचारवन्तः सिद्धा नाम महाभागा समाप्तज्ञाननिष्ठय ते भवन्ति सिद्धा। सिद्धा नाम महाभागा सिद्धा नाम महाभागा समाप्त ज्ञान निश्चय समाप्त प्राप्तं पूर्णतां प्राप्तं येषां ज्ञाननिश्चयः त्रिकाण्डाशेषवेदस्य महातात्पर्यं कस्मिन् अर्थे वर्तते इति ये निश्चिताः सन्ति धिया समाप्तकर्माणः चरणैरन्विताशु वै धिया बुद्धिपूर्वकं समाप्तकर्माणः अर्थात यही कर्मणाः कृतकृत्याः सन्ति। धिया समाप्तकर्माणः बुद्ध्या येष यही समाप्तकर्माणः यद्वा बुद्धि ज्ञाननिष्ठया सर्वत्यागपूर्वकं ज्ञाननिष्ठया स्थिता अन्येवा सिद्धाः धिया समाप्तकर्माणः चरणैरन्विता शुभैः शुभैः चरणैरन्विताः चरणं पवित्रं विततं पुराणं तेन तेन पूतेन अतिपाप्मानमरातिं सन्तरेम चरणैः आचरणैर्वा शुभैः आचरणैरन्विताः आसमाप्ते समास्थाय चतुर्णाम एकमाशो मृत्युपर्यन्तं तैः ये अनाश्रमी न तिष्ठेत दिनमेकमपि द्विजः इति वचनात् ते क्व तिष्ठन्ति असमाप्तेः अप्रायणात् चतुर्णाम एकमाश्रम गृही वा बटुः वा वनस्थः वा संन्यस्तः वा एवं चतुर्षु कस्मिंश्चित् एकस्मिन् आश्रमे तेषाम् अवस्थितिः भवति भवेत् वा विवेकजां परां प्राप्य कर्मणुन्ते शुभां धियम् एवं शतवार्षिकं पांचकालिकम् अछिद्रं कुर्वाणाः तस्मिन् कस्मिंश्चित् तत्र छिद्रं न भवति पांचकालिकं यतेषां भवति अभिगमन इज्या
अभिगमन स्वाध्याय योग इत्यादि पांचकालिकं यद् भवति तं शतवर्षपर्यन्तं शतवार्षिकं यावदायुः कुर्वाणाः विवेकजां परां प्राप्य अवस्थां परां बुद्धिं प्राप्य कर्मणोऽन्ते शुभां धियम् प्रद्योतमान विज्ञान इहापि ज्ञानकर्मणोः समुच्चयः न स्वीकृतः प्रद्योतमान विज्ञान निरधूत प्राकृतोद्यमः येषां विज्ञानं इदं विवेकख्यातिः येषां भवति विवेकख्यातिः यद्वा येषां ज्ञानदीप्तिः योगाङ्गानुष्ठानात् अशुद्धिक्षये अविवेकख्याते ज्ञानदीप्तिः अज्ञानदीप्तिर्विवेकख्यातिर्वा तो येषां प्रद्योतमान विज्ञान निर्धूत प्राकृतोद्यमाः प्राकृतोद्यमाः ये विषेन्द्रिय सुखेषु प्राकृतेषु अर्थात ये संस्कृत प्रतियोगित्वात् प्राकृतोद्यमाः निर्धूता तेभ्यः विनिर्मुक्ता ये प्राकृतोद्यमाः सहस्रार्चिषमीशानम् इत्थं भूता सहस्रार्चिषमीशानं सहस्रार्चिः भगवान सूर्यः यद्वा सुदर्शनः लक्ष्मीपतिं मनाविलं स्वच्छं शुद्धं लक्ष्मी पतिं क्षेत्रज्ञं सर्वभूतानां वासुदेवं विशन्ति ते क्षेत्रज्ञं सर्वभूतेषु सर्वक्षेत्रेषु क्षेत्रज्ञं विद्धिमां किं गीतासु वर्तते नानासु क्षेत्रेषु शतसु क्षेत्रज्ञम् एकः अहमेव इति तत्र प्रोक्तम् इहापि क्षेत्रज्ञं सर्वभूतानां क्षेत्रज्ञं तत्र क्षेत्रं गीता इत्यस्मात् क्षेत्रम् इति पदस्य विवरणं 13वें अध्याये वर्तते तत्क्षेत्रं यचयादृक् यदि विकारी यतश्च यत् स च यो यत्प्रभावश्च तत्समासेन मे शृणु ऋषिभिर्बहुधा गीतं छन्दोभिर्विधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः महाभूतानि अहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकं च पञ्चचेन्द्रियगोचरं तादृशं सुखं दुःखं सङ्घातश्चेतनाधृतिः इति क्षेत्रं समासेन सविकारमुदाहृतम् ईदृशस्य क्षेत्रस्य तत्क्षेत्रं यच्च सर्वेषु क्षेत्रेषु क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत गीतायां भगवता प्रोक्तं कि माम् एकं सर्वक्षेत्रेषु क्षेत्रज्ञं विद्धि क्षेत्रेषु नानासु सत्सु अपि क्षेत्रज्ञः अहमेव एकलः सर्वभूतानां क्षेत्रज्ञं वासुदेवं विशन्ति एवं सद्ब्रह्मयाजिनः इत्यस्मादारभ्य निर्धूत प्राकृतोद्यमः और प्रद्योतमान विज्ञान निर्धूत प्राकृतोद्यमः इति षोडशने षड्भिः श्लोकभिः यदुक्तं तम् आचरन् ते क्षेत्रज्ञं वासुदेवं विशन्ति अर्थात भगवता सायुज्यं प्राप्नु भगवद्भावं प्राप्नुवन्ति भगवत् प्राप्तिरेव भगवद्भाव प्राप्तिः अग्रे पठ्यताम् गार्हस्थ्य समान्तरोपजीव्यत्वम् अग्निमान् बहुमात्रावान् एकः कौटुम्ब आश्रमः व्रतादिनिरतः शुद्धास्त्रयोन्ये नग्नयस्मृताः कौटुम्बमुपजीवन्ति ते त्रयो ह्यूर्ध्वरेतसः। गृहस्थ प्रशंसा अत्र वर्तते यतो हि ब्रह्मचारिणाम् अनस्थानां सन्न्यस्तानाम् आश्रयः गृहस्थः भवति गृहस्थस्य किं भवति सर्वभूतरक्षे जिया तत्र कौटुम्ब आश्रमः अग्निमान् अग्निमादानम् अत्र कौटुम्ब भङ्ग्याः सर्वेषामेव अत्र प्रशस्ता नास्ति ये वह्निमान् अत्र समाहिताग्नयः सन्ति आहिताग्नयः ये कौटुम्ब आश्रमे स्थिताः बहुमात्रावान् एकः तत्र बहवः सन्ति व्रतादिनिरताः शुद्धाः सन्ति त्रयो अन्ये अनग्नयस्मृताः अन्ये ये आश्रमाः ब्रह्मचारी गृहस्थ सन्न्यस्ताः ते व्रतादिषु निरता भवन्ति शुद्धा भवन्ति शुद्धा नाम येषां
द्विगुणितं त्रिगुणितं चतुर्गुणितं शौचं भवति गृहस्थम् अपेक्षा। शुद्धाः त्रयो अन्ये अनग्नयः। तो अनग्नयः ते अनग्नय ब्रह्मचारिणाः अपि यावत् अग्न्याधानं तावत् न भवन्ति। एतेषाम् अग्निहोत्र संस्कारात् पूर्वं ते अनग्नयः मन्यन्ते। गृह वानप्रस्थः अपि द्विविधः भवति। तस्तु अग्नेः उद्वासनात् अनन्तरं भवति। एके साग्निका अपि ब्रह्मचारिणः वानप्रस्थाः भवन्ति स्म और अग्निं स्वप्राण समारोप्य भवन्ति यतयः चतुर्थाश्रमिणः। कौटुम्बम् उपजीवन्ति ते त्रयो ऊर्ध्वरे। ते ऊर्ध्वरेतसः भवन्ति, अर्थात् तेषां स्त्रीप्रसङ्गादिकं न क्रियते अन्येभ्यः। ते कौटुम्बम् उपजीवन्ति। कौटुम्बः गृहस्थाः तेषां भरणादिकं कुर्वन्ति वृत्ति भिक्षादि प्रदानेन। वानप्रस्थः अपि भिक्षुः, वानप्रस्थः अपि भिक्षुः, वटुः अपि भिक्षुः और अन्त्याश्रमिणः अपि भिक्षवः। अतएव गृहस्थाश्रम में सर्वोपकारक आश्रम आधार होता है। ब्रह्मचारी वनस्थश्च विद्यार्थी गुरुपोषकः अध्वग क्षीणवृत्तिश्च षडे में भिक्षव स्मृतः। षड्विधा भिक्षव गदिता सात्विकी रीति इति ते क्लेशतो मुने। अत्रापि भंग्या ये स्वगृहस्थोचितं धर्मं पालयन्ति। कौटुंब आश्रमे स्थिताः। कौटुंब आश्रमे भी एक ते आहिताग्नीनामेव अत्र प्रसंगः। गदिता सात्विकी रीति इत्युक्ते लेशतो मुने अथ त्रय्यादि रीति कथनारंभः। एतावता सात्विकी रीतिर्लेशतः सात्विकी रीतिः संक्षेपेण एतावता प्राप्तम्। एतावता मया कथितम्। ये हरिबुद्धः भगवान् नारदाय कथयति। एतावता मया सात्विकी रीतिः वर्णाश्रम धर्म संबंधी कस्मिन् वर्णे वर्णस्य किं करणीयं किं भवति केन वर्णेन कस्मिन् आश्रमे स्थेयम् इति सात्विकी रीतिः मया संक्षेपेण प्रोक्तम्। एवं विस्तरतो मेद्य रीतिमन्यां निशामय। अन्या नाम ये सात्विकी श्रौतमार्गात् पृथक् भूता स्मार्तादि रीतिः इदानीम् उच्यते। मुखबाहुपज्जानां त्रय्याद्यधिकारः त्रैवर्णिकानां त्रय्यां वेदे अधिकारः। त्रैवर्णिकानां वेदे अधिकारः किन्तु केवलम् अध्ययने अधिकारः। अध्ययने अधिकारः, अनुष्ठाने अधिकारः, अध्यापने अधिकारः नास्ति। अध्ययने यजने अधिकारः, याजने नहीं। अध्ययने अधिकारः, अध्यापने नहीं। दाने अधिकारः, दाने अधिकारः, आदाने नहीं। ब्राह्मणेव दान कर्तुमपि तत्र षट्कर्मसु अधिकारः ब्राह्मणानामेव भवति। क्षत्रियाणां वैश्यानां च अध्ययने अधिकारः, अध्यापनादौ नहीं। त्रय्यादीनां ते ये हि ब्रह्ममुखादिभ्यो वर्णाश्चत्वार उद्गताः। मुखादिभ्य ब्रह्ममुखादिभ्य अत्र ब्रह्म इत्यत्र अनिरुद्धादिक्रमेण मानवादिक्रमेण तत्रापि ब्रह्मणः एव आपाततः एतेषां कर्तृत्वं स्वीकार्यं। गीतायामपि किं वर्तते? चातुर्वर्ण्यं मया सृष्टं गुणकर्मविभागशः मया सृष्टम्, अर्थात मत्तः उत्पन्नः। तो ये मानव रीत्या यद्वा अनिरुद्धस्य मुखादिभ्यः यत् प्रोक्तं पुरुषस्य मुखादिभ्यः तत् केवलं तत् परंपरया एव। परंपरया येषां सृष्टिः तु ब्रह्ममुखादिभ्यः ब्रह्मणः एव मुखादिभ्यः एतेषाम् उत्पत्तिः। ते सम्यक् अधिकुर्वन्ति त्रय्यादीनां चतुष्टयम्। ये चत्वारः वर्णाः त्रय्यादीनां चतुष्टयं सम्यक् अधिकुर्वन्ति तेन ते यतो हि ब्रह्मसम्बन्धात् येषाम् अधिकारः त्रय्यादीनां चतुष्टयं
चतुष्टयस्य अस्य किं फलं किम् अर्थः किं कृतं त्रयी स्था एव सिद्ध्यन्ति सांख्यादिष्वपि चत्रिषु आरोहन्तीमिच्छया तेऽपि सात्वतं शासनं परम् ते सम्यक् कुर्वन्ति उत्तरार्धस्य न पूर्वार्धस्य एकविंशतितमस्य पूर्वार्धम् पूर्वार्धम ते सम्यक अधिकुर्वन्ति ऑब्वियस दो चार ब्राह्मणादि चार वर्ण ब्रह्मदेव के मुख से उत्पन्न हुए वे ही ठीक प्रकार से त्रयी वेद आदि पर अधिकार रखते हैं। तो त्रयी के अधिकारी हैं वे ही सांख्य पाशुपत तथा योग शास्त्रों में सिद्धि प्राप्त करते हैं। पाशुपत योग त्रयी चतुष्टयम् त्रयी स्था एव सिद्ध्यन्ति सांख्यादिषु अपि चत्रिषु आरोहन्ति इच्छया तेऽपि सात्वतं शासनं परम् ये केवलं त्रयी धर्मं ये आश्रयन्ति तेऽपि सिद्ध्यन्ति ये सांख्यादि दर्शनान् आश्रयन्ति सांख्य योग पाशुपत इत्यादि मतं तेऽपि सिद्ध्यन्ति आरोहन्ति छया तेऽपि सात्वतं शासनं परम् इच्छया अर्थात भगवदिच्छया भगवता अनुग्रहीता तेऽपि परमं सात्वतं शासनम् आरोहन् स्वातन्त्र्येणापि सांख्यादीनां त्रय्य वैदिकानां सिद्धिर्भवति यदि ते परम्परया अस्मिन् अधिकारयितुं ये त्रयी सांख्य इत्यादीनां अनुशीलनं कुर्वन्ति तेऽपि सात्वते शासने शासनम् आरोहन्ति साक्षात् अपि और परंपरया प्राप्ता पाशुपदम ये ही धर्मं ब्राह्मण पूर्वकाः न हि धर्मम् अनुतिष्ठन्ति त्रयीस्थं ते पुनर्मुने पंचरात्रं प्रविश्येव नान्यं धर्म वितन्वते निष्करमाणा स्मृता संख्या प्रसंख्यानैक तत्परा। इदानीं ये ब्राह्मण पूर्वका ब्राह्मणादयः ये क्षत्रिय ब्राह्मण क्षत्रिय वैश्यादिषु ये पाशुपते धर्मे दीक्षिताः ते वैदिकं धर्मं नानुतिष्ठन्ति। अत्र पाशुपतमतं पशुपाशविमोक्षाय तत्र पाशुपतमतं क्वचित् केचित् स्वंशेषु वेदविरुद्धः केचित् स्वंशेषु वेदप्रमाणं स्वीकुर्वन्ति केचित् स्वंशेषु न स्वीकुर्वन्ति। ते त्रयी वैदिकं धर्मम् अर्थात यज्ञादिरेव धर्मः तेन इष्टदत्तपूर्त इत्यादीन् नानुतिष्ठन्ति। ते केवलं शिवप्रसादनाय एव यत्किमपि कुर्वन्ति केवलं तत्र कर्तव्यबुद्ध्या एतेषां प्रवृत्तिर्न भवति। पंचरात्रं प्रविश्य एव नान्यं धर्मं वितन्वते। किन्तु पंचरात्रं यदि पंचरात्रे ते प्रविष्टाः तो तदनन्तरम् अन्येषां धर्माणां तत्र अधिकारः नान्यं धर्मं वितन्वते। ये अस्य हिन्द्यां पठ्यताम्। मुने ते पुनः त्रयीस्थं धर्मं नानुतिष्ठन्ते। हे मुने पुनः वे त्रयी धर्म के आचरण के अधिकारी नहीं रहते। इसी प्रकार पांचरात्र में प्रवेश करने वालों को अन्य धर्म में अधिकार नहीं है। ये पांचरात्रे प्रवेश चतुर्षु वेदेषु श्रेयम् अनुपलभमानः शाण्डिल्यः भक्तिशास्त्रं निरमायि प्रणीतवान्। एवं एतेषामपि वेद प्रामाण्य भवतु शास्त्र रक्षणं भक्तेरूर्ध्वम्। भक्ति सूत्रे भी तो शाण्डिल्यादि मते भी वेद प्रामाण्यम एकांततः न स्वीक्रियते। तो ये पाशुपत धर्मे भी एवं एव भवति। त्रयी वैदिकं धर्मं ते नानुतिष्ठन्ति। निष्कर्माणः स्मृता सांख्या प्रसंखानैक तत्पराः नित्यनैमित्तिकैर्युक्तो योगी योगांगवांछया। तो धर्मस्य अनुष्ठानं तत्र न भवति। पाशुपते भी न भवति पांचरात्रे भी न भवति और सांख्याः ते केवलं प्रसंख्यानम् अर्थात चिन्तन मननम् एव कुर्वन्ति सांख्यमतावलम्बिनः।
योगिनः अपि नित्यनैमित्तिकैर्युक्तो योगी योगाङ्गवाञ्छया। योगिनः अपि नित्यनैमित्तिकेषु यमनियमादीनां पालनं तर्हि एव कुर्वन्ति यदि योगाङ्गत्वेन स्वीकृतम्। एषः पुंसां परो धर्मः यद् योगेन आत्मदर्शनम् इति गौतमः। तो गौतम मते योग एव धर्मः। योगी भी अन्यत् कश्चित् धर्मः नानुष्ठेयो। कुर्यादलब्धलाभाय लब्धवृद्धय एव च ब्रह्मिष्ठो वैदिकं कर्म नित्यं नैमित्तिकं तथा त्रय्यादिमार्गारीतिर्नारदेशा प्रदर्शिता। तो इति सांख्यापि तत्र धर्मादौ नाधिकृताः योगिनः केवलं योगाङ्गेषु उत्तरोत्तरेषु अन्तरङ्गतमेषु आरुरुक्षया एव धर्मान् अनुपालयन्ति। पाशुपतापि न कुर्वन्ति, पञ्चरात्राः अपि धर्मानुष्ठानं न कुर्वन्ति, किन्तु वैदिकाः ब्राह्मणाः ब्रह्मनिष्ठाः नित्यं नैमित्तिकं कर्म कुर्यात् अलब्धलाभाय। किमर्थं कुर्यात्? अलब्धलाभाय, प्राप्तस्य अप्राप्तस्य प्राप्त्यर्थम्। अलब्धलाभः ब्रह्मलोकादि प्राप्तिः। लब्धवृद्धय एव च, लब्ध ब्रह्मवर्चसित्वा इत्यादीनां वृद्ध्यर्थम् ब्रह्मिष्ठेन वैदिकेन ब्राह्मणेन नित्यं नैमित्तिकं कर्म अवश्यमेव करणीयम्। नित्यं कर्म भवति स्नान संध्या अग्निहोत्रादिकम्, उपासनादि, गुरुज्येष्ठाभिवन्दनं। नैमित्तिकं भवति दर्शपौर्णमासाभ्यां यजेत। त्रय्यादि मार्गगारीतिः नारदेशा प्रकीर्तिता। हे नारद, एषा वैदिकी रीतिः वर्तते। वर्णाश येषां प्रपत्तिरेव धर्मः, योगिनां चित्तैकाग्रता एव धर्मः, सांख्यानां केवलं ईक्षणं चिन्तनं मननम् एव तावत् धर्मः। वेदोक्तं धर्म एभ्यः पाशुपत पांचरात्र सांख्य योगादिभिः न सत्क्रियते। वर्णाश्रम विभागं मे धर्मैः सह निशामय वर्णाश्चत्वार उत्तिष्ठा ब्राह्मणादिक्रमेण ये अधीयीरंस्त्रयो वर्णाः पूर्वे भूत्वा द्विजातयः चतुर्थ एकजातिस्तान् श्रुते शुश्रूषेत अनहंकृतः। अहंकारवर्जः चतुर्थः एकजातिः अर्थात अन्त्यजः तान् ब्राह्मण क्षत्रिय वैश्यानां सेवां कुर्यात् द्विजसेवया। अधीयीनस्तयो वर्णाः पूर्वपादौ द्विजन्मं संप्राप्य सावित्रजन्मानन्तरं ब्रह्म वेदारंभपूर्वकं त्रयोः वर्णाः अधीयीरन् अर्थात अध्ययनं वेदाध्ययनं कुर्युः। ब्राह्मणो नाम यो वर्ण आद्यो ब्रह्ममुखोद्गतः स त्रीन् अध्यापयेदेतान् ब्राह्मणादीन् अनुक्रमात्। ब्राह्मण क्षत्रिय वैश्य इत्यादीन् त्रीन् अध्यापयेत्, ब्राह्मणः अध्यापयेत्। याजयेत् च यथा कामं यजनम् अपि कारयेत्। वृत्त्यर्थम् अनसूयया, वृत्त्यर्थं तेन याजनेन यत् दक्षिणादिकं प्राप्यते कुटुम्बवर्णाय तत् अनसूयया याजनम् अपि कुर्यात्। त्रिभ्यश्च प्रतिगृह्णीयात् एष वैशेषिको विधिः। त्रिभ्यश्च ब्राह्मण क्षत्रिय वैश्य ब्राह्मणेभ्यः भी प्रतिगृह्णीयात्, वैश्येभ्यः प्रतिगृह्णीयात् और क्षत्रियेभ्यः प्रतिगृह्णीयात्, किन्तु क्षत्रियः न प्रतिगृह्णीयात्, वैश्यः न प्रतिगृह्णीयात्, शूद्रश्च न प्रतिगृह्णीयात्। स्पष्टम्? स्पष्टं स्वामीजी। अच्छा। शस्त्रधारणादिकं क्षत्रियस्य यथा अध्ययनम् अध्यापनं यजनं याजनं और दानम और आदानम। दानस्य ग्रहणं दानस्य दानं तत् ब्राह्मणानां भवति। तद्वत् शस्त्रादिधारणं क्षत्रियस्य। शस्त्रादिधारणं धर्म, शस्त्राणां धारणं नित्यं क्षत्रजातिर्विशेषणं। क्षत्रियेण शस्त्रधारणं नाम असिजीविनः भूयात् युद्धादौ। क्षतत्राणं यथा शास्त्रं प्रजानां परिपालनं क्षतत्राणं
ये क्षतस्य क्षतात् क्षत भवति व्रण इत्यादिकं येभ्यः यत् आघातादिभ्यः जनान् त्रायते यथा शास्त्रं प्रजानां शास्त्रोक्तेन विधानेन प्रजानां परिपालनं क्षत्रियाणां धर्मः। कृष्यादीनां वैश्यस्य विशो वैशेषिकी वृत्तिः कृषिगोरक्षवाणिज्यं। वैश्यानां कृषि गोरक्षवाणिज्यम्। इज्याध्ययनदानानि त्रयाणां तुल्यानि। इज्या यज्ञः अध्ययनदानं तु द्विजातीनामिदं समं त्रयाणां तुल्यं नित्यं धर्मार्थमेव एतत् तत्र हिंसादिवर्जनं। तत्र हिंसादिवर्जनं ये केवलं धर्मार्थम् एव तत् यजनम् अध्ययनं दानं भवति। यज्ञादौ हिंसा न करणीयम् इति हिंसादिवर्जनं। हिंसा तत्र हिंसादिवर्जनं। शुश्रूषा शूद्रस्य धर्मो वृत्त्यर्थः च। शुश्रूषैव तु शूद्रस्य धर्मो वृत्त्यर्थमेव च। श्रेष्ठा ब्राह्मण शुश्रूषा कनिष्ठे त्वपरि स्मृति। ब्राह्मणानां ये शूद्रः यदि सेवां कुर्यात् तत् श्रेष्ठतमः, क्षत्रियादीनां मध्यमः, वैश्यस्य कनिष्ठः। चतुर्णां सामान्यधर्मः अहिंसा सत्यमक्रोधः स्वदार निरतिर्दया चतुर्षु एतेषु धर्मोऽयं सामान्येन विधीयते। चतुर्षु वर्णेषु अहिंसा, सत्यः, अक्रोधः और परदार परस्त्री गमन इत्यादि स्वदार निरति ही केवलम स्व स्वदार पर्यंतम एव स्वदार ऋतुगमनम एव तावत् भवेत्। और दया भूतेषु ये चतुर्षु सामान्येन चतुर्षु वर्णेषु ब्राह्मण क्षत्रिय वैश्य शूद्राणां सामान्यमेतत् सामान्यम अयम धर्मः। ब्राह्मणश्चतुराश्रम्यं क्षत्रस्य च कथंचन। ब्राह्मणाः चतुराश्रम ब्राह्मण क्षत्रिय वैश्य ब्राह्मणानां ब्रह्मचारी गृहस्थ वानप्रस्थ और संन्यस्त एवं चतुर्विधम आश्रमं ब्राह्मणानां। क्षत्रियस्य तु कथंचन। क्षत्रियस्य त्रयं चाद्यं क्षत्रविशोः त्रयम् आद्यं ब्रह्मचारी गृहस्थ वानप्रस्थ क्षत्रियस्य विशोर्नियतं धर्मलक्षणम् आचार्य जन्मः। अत्र क्षत्रस्य तु कथंचन त्रयं चाद्य। अस्य हिन्द्यां 35तमः श्लोकः कथम् अनुदितम्? ब्रह्मचर्य ब्राह्मण के लिए चारों आश्रम विहित हैं, किंतु क्षत्रिय के किसी प्रकार नहीं। क्षत्रिय और वैश्य आदि के लिए 3 ब्रह्मचर्य, गृहस्थ और वानप्रस्थ आश्रम नियत रूप से धर्म के रूप में कहे गए। श्रवणम् नियतं धर्म लक्षणम्। त्रैवर्णिकानां प्राग उपनयनात् कामचारः। यावत् व्रतबन्धः व्रतं न भवति द्वितीयं जन्म तावत् तेषां पुण्यपापव्यवस्था न भवति। आचार्या जन्मनः पूर्वम् अव्रतास्ते द्विजातयः। सर्वेऽपि द्विजातयः आचार्यात् यदानीम् आचार्यगर्भे आचार्यात् यदानीं जन्म न भवति तदानीं ते सर्वे अव्रता इति मन्यन्ते। उपनयने द्वितीयं जन्म आचार्यात् जन्म सावित्र्यां द्वितीयं दिव्यमिष्यति। तस्य आचार्यात् यदि सावित्री सावित्र्याः उपदेशानन्तरं ते द्विजातयः तेषां द्वितीयं जन्म मन्यते। ते त्रयो यज्ञदीक्षायां जन्म प्राप्य तृतीयकम्। तदनन्तरं तेषाम् अग्निहोत्र वानप्रस्थोचितं यदि यज्ञे दीक्षा भवति अग्न्याधानं ज्योतिष्ठोम इत्यादिषु तेषां दीक्षा भवति जन्म प्राप्य तृतीयं जन्म भवति विद्याजन्म। तेषां स्वाध्यायनिष्ठानां देवतुल्यत्वं। ते ब्राह्मणाः सवनस्था आर्याः सवनान्ते यथाक्रमं सवनस्थार्याः सवनान्ते यथाक्रमं स्वाध्याये वर्तमानास्ते देवा सर्वेऽपि ते त्रयः। ते त्रयः अत्र ब्राह्मणाः। ब्राह्मणेषु ये यज्ञदीक्षा इत्यादिकं येन येष तृतीयं जन्म प्राप्तं स्वाध्याये वर्तमानाः स्वाध्याये निरता ते देवाः ते बहुसुराः देवतातुल्याः भवन्ति दिव्या भवन्ति। तो एतावता वर्णानां धर्माः इति ते कथता वर्णा आश्रमानपि मे शृणु
उपकुर्वाण ब्रह्मचारी धर्माः। आचार्या जन्म संप्राप्य तदन्ते नियतं वसन् तद्धर्मकारी तन्निष्ठस्तद्भक्तस्तत्परायणः तन्निवेदित सर्वार्थो भिक्षार्थे तत्कुलाद् बहिः कर्मशेषेण चाचार्यादिच्छन् स्वाध्यायमत्परः। स्वाध्यायं आचार्यात् यदानीम् उपकुर्वाणः ब्रह्मचारिणः यदानीम् उपनीयन्ते तो आचार्यात् जन्म संप्राप्य तदन्ते आचार्यस्य सन्निकटे तिष्ठेत्, आचार्यस्य सन्निकटे तेषां निवासः स्यात्। तद्धर्मकारी बटूनां द्विजस्य आचार्यसेवनं, द्विजस्य आचार्यसेवनं शमो हिंसा यथेर्धर्मः तपईक्षावनौकसां गृहस्थस्य भूतरक्षेज्या द्विजस्य आचार्यसेवनं। द्विजः आचार्यः बटुः उपकुर्वाणः तद्धर्मकारी तन्निष्ठः तद्भक्तः तत्परायणः तत् नाम आचार्यः। तन्निवेदित सर्वार्थो आचार्याय सर्वं निवेदयेत्। भिक्षार्थी तत्कुलात् बहिः आचार्य कुलात् बहिः भिक्षा क्रियते, आचार्य कुले भिक्षा भी न क्रियते। ये उपकुर्वाण ब्रह्मचारिणः ये आचार्य कुले निवसन्ति तेभ्यः आचार्यस्य गृहे भिक्षा न करणीया। कर्मशेषेण चाचार्यात् इच्छन् स्वाध्यायमत्परः। आचार्यात् कर्मशेषेण अर्थात् ये स्वाध्याय विधि या वर्तते तत् आचार्यात् स्वाध्यायमत्परः। चत्वारिंशत् स्वाध्यायमत्परः भिक्षा लेकर अन्न मांग बोले आचार्य से ही स्वाध्याय की इच्छा रखी। उपासीत बहिसंध्ये नित्यस्नायनसूयकः। नित्यस्नायी नित्यस्नानं कुर्यात् और बहिसंध्या संध्ये इति द्विवचनं वर्तते। संध्या संध्ये उपासीत बहिः तडागादौ गत्वा संध्यादिकम् उपासीत। नित्यस्नायी अनसूयकः नित्यस्नानं कुर्यात् और असूया निद्रा निंदा असूया इत्यादिषु प्रवृत्तः न भूयात्। कुर्वन् इन्द्रिय संरोधम् इन्द्रियाणां निरोधं कुर्वाणः भूतानाम् अनुकंपकः सर्वेषु भूतेषु दयां कुर्यात्। बहिं समिद्भिरिन्धानः इंधान उभे संध्ये समाहितः। उभे संध्ये द्विवचनं। प्रातः काले और सायाह्ने अग्नेः समिधादानं कुर्यात्। धर्मज्ञ समयस्थं धर्मज्ञः धर्मस्य ज्ञाता समयः नियमानां पालनं कुर्वाणः चाप्याचरन् आत्मनो व्रतम् आत्मव्रतम् आचरन् उपकुर्वाणको नाम स्वाध्याये सिद्ध्यति द्विजः। उपकुर्वाण नाम यः द्विजः सः स्वाध्याये अध्ययनानन्तरं किं करोति सिद्धिं प्राप्नोति। एतावता उपकुर्वाणानां धर्मः। वेदस्नायी व्रतस्नायी गुरवे दक्षिणां ददत् प्राप्यानुज्ञां गुरोरिच्छेत् चतुर्णामेकमाश्रमम्। वेदस्नायी वेदव्रतानंतर वेदस्नायी तदनन्तरं व्रतस्नायी तदनन्तरं गुरवे आचार्याय प्रियं दक्षिणाम् आचार्याय प्रियं धनमाहृत्य प्रजातन्त्वं न विवच्छेत् सीः प्राप्तानुज्ञाम्। आचार्यस्य आज्ञया गुरोरिच्छेत् चतुर्णाम् एकम् आश्रमम्। अनुज्ञां प्राप्य चतुर्णाम् एकम् आश्रमम् इच्छेत्। गुरोः अनुज्ञातः ब्रह्मचारी वा यावदायुः तिष्ठेत् यद्वा ग्रहीभूयात् यद्वा वनीभूयात् यद्वा प्रव्रजेत् आश्रमात् आश्रमं गच्छेत्। एतावता उपकुर्वाणानां धर्मः आसीत्। यदि चेत् ब्रह्मचर्यं स ब्रह्मचारी स्वमाश्रमम् आचार्यमेव सेवेत युक्त्वा देहपातनात्। यावदायुः गुरुकुले तिष्ठन् अत्यन्तम् अवसादयन् आत्मानं ते भवन्ति नैष्ठिका ब्रह्मचारी। जिज्ञासुः
ब्रह्मचारी जिज्ञासु ब्रह्मचारी जिज्ञासुर्ब्रह्मचारी स लभेत ज्ञानम उत्तमम्। यह यावदायु ब्रह्मचारी व्रतं गृहीत्वा शास्त्राणां मोक्षशास्त्राणाम् अध्ययनं करोति ते तस्य उत्तमं ज्ञानं भवति, अन्यथा पुण्यलोपः स्यात् इति वेदानुशासनम्। यदि जिज्ञासुः ब्रह्मचारी उत्तमं ज्ञानं प्राप्नोति तर्हि एव तस्य पुण्यं सुकृतं भवति, अन्यथा तस्य पुण्यं नश्यति। पुण्यं कथं नश्यति? यतोहि अस्य प्रायश्चित्तं न पश्यामि येन शुध्येत् स आत्महा इति यथा उपकुर्वाणानाम् अवकीर्णी व्रतस्य प्रायश्चित्तं भवति। उपकुर्वाणा ब्रह्मचारिणः यदि एतेषां व्रतलोपः व्रतः खण्ड्यते व्रतं खण्ड्यते इमे प्रायश्चित्तिना भवन्ति। भ्रात्यस्तोम अन्यत् किं भवति? अवकीर्णी व्रतस्य प्रायश्चित्तं भवति। तद्वत् नैष्ठिकस्य न भवति। यदि नैष्ठिकः ज्ञाननिष्ठया स्थितः तर्हि एव तस्य तत्त्वज्ञानं प्राप्नोति, अन्यथा तस्य पुण्यलोपः स्यात्। तमारूढच्युतं विदुः इति श्रीमद्भागवतम्। स्पष्टम्? गृहस्थधर्माः पठन्तु। अथ चेत् रोचयेत् कर्तुं गार्हस्थ्यं धर्ममुत्तमं लब्धानुज्ञो गुरो स्नात्वा सम्प्राप्य विधिवत् स्त्रियं तया स चरेत् धर्मं नित्यं स्वाध्याय तत्परः श्राद्धगत् सत्यवादी च नित्यं चैवातिथिप्रियः संकोचिनीं चरन् वृत्तिम् अनुसूयुरलोलुपः स्नातकव्रतशाली च पंचयज्ञपरायणाः पंचकालरतो नित्यं दया क्षान्ति धृतिस्थितिः। स्नातकः व्रतशाली पंचयज्ञपरायणः। पंच भूतयज्ञ, अतिथियज्ञ, भूतयज्ञ, ऋषियज्ञ, देवयज्ञ, पंचविधेषु यज्ञेषु पंचसूना गृहस्थस्य तस्मात् स्वैरं न विन्दते, अतएव पंचयज्ञकृत श्राद्धकृत। अथ चेद रोचयेत कर्तुं गार्हस्थ्यं धर्ममुत्तमं लब्धानुज्ञो गुरो स्नात्वा गुरु आज्ञां प्राप्य स्नात्वा सम्प्राप्य विधिवत् स्त्रियं तया सह धर्मं चरेत् नित्यं स्वाध्याय तत्परः। तत्र गृहस्थोचितं स्नातकोचितं यद्भवति श्राद्धकृत सत्यवादी अतिथिप्रियः संकोचिनीं चरन् संकोचिनीं वृत्तिं संकोच वृत्तिं कम से कम निर्वाह करने वाली वृत्ति। हाँ, संकोच वृत्तिं चरन् स्नातक व्रतशाली च अर्थात प्रतिग्रहादौ संकुचिताशयः स्यात्। स्नातक व्रतशाली च स्नातकानां स्नातकोचितानां व्रतानां पालनं कुर्यात्। स्नातकोचिताः व्रताः ज्ञायन्ते। न बाहुभ्यां नदीं तरेत्, न वृक्षम् आरोहेत्, न जीर्णात् द्वारात् भवनं प्रविशेत्। स्नातकता भटूनां धर्माः सन्ति, तद्वत् स्नातकानां समावर्तनानन्तरम् अपि धर्माणां पालनं भवति। उष्णीषी स्यात्, कुण्डली स्यात्, सदैव दण्डं गृहीत्वा तत्र बहवः नियमाः सन्ति गृहस्थानां। वृक्षम् अपि न आरुह्यते। न बाहुभ्यां नदीं तरेत्। पंचकालरतो नित्यं दया क्षान्ति धृतिस्थितिः अक्रोध सत्यर्हि विद्या शौचास्तेय पदमस्थिताः अनायासो यकृपणः शास्त्रीये मंगले रतः मनसा कर्मणा वापि यज्ञान् सर्वान् समाचरेत्। मनसापि आचरेत्, कर्मणापि आचरेत्। निष्कामकर्मिणो गृहस्थस्यापि मोक्ष प्राप्तिः। यदि गृहस्थ धर्मान् पालयन् और फलाभिसन्धिरहितम् ईश्वरार्पण बुद्ध्या गृहस्थोचितानां धर्माणां पालनं कुर्यात् तस्य परंपरया विवेक वैराग्य परिपाक पूर्वकं ज्ञाने योग्यता भवति, तेन मोक्ष प्राप्तिः भवति। अकामहतया बुद्ध्या त्यक्ताहंकार लोभया सत्तर्क व्यवसायाभ्यां लोचनाभ्येत्य संभवम्।
श्रौतस्मात् क्रिया नित्यो नित्यनैमित्तिके रतः ईदृग्गृहस्थो जिज्ञासुः प्राप्य ज्ञानम् अनुत्तमं प्राप्त वेदांत विज्ञानो वैष्णवं श्रयते परम्। इत्थम् ईदृशाः गृहस्थाः जिज्ञासु सन् अनुत्तमं ज्ञानं प्राप्य वेदांत विज्ञानवान् भूत्वा परमं वैष्णवं पदं प्राप्नोति आश्रयति। ये निष्कामस्य अकामहतया बुद्ध्या यदि गार्हस्थ्य धर्मे निरतः तस्य ज्ञाने योग्यता विवेक वैराग्यादि परिपाकः भवति, ज्ञाने योग्यता प्राप्यते, तेन मोक्षः भवति। किंतु यदि सकामः गृहस्थः ब्रह्मलोकव्याप्ति, सकामः नाम मम अमुकस्य अमुकगोत्रोत्पन्नस्य इह जन्मनि जन्मान्तरे वा सपुत्रस्य सकुटुम्बस्य सर्वेषां कृते ऐहिकामुष्मिक चतुर्विध पुरुषार्थ सिद्धि द्वारा ऐहिकामुष्मिक अभिवृद्ध्यर्थं यदि सकामो भावेन यदा गृहस्थाः कुर्वन्ति तद्वत् कुर्यात् केवलो धर्म नित्यवसौ ब्रह्मलोके महीयते। यदि केवलं धर्मपालनं करोति सकामः वा निष्कामः वा इति तस्य तत्र तस्य नास्ति कश्चित् आग्रहः, तस्य ब्रह्मलोक प्राप्ति ब्रह्मसायुज्यं भवति। वानप्रस्थधर्म गार्हस्थ्याद् अथवा पूर्वं वानप्रस्थं श्रयेत् पदम्। गार्हस्थ्यात् पूर्वं वि वानप्रस्थं श्रयेत् अथवा ब्रह्मचर्यादेव वानप्रस्थं पदं श्रयेत्। यस्य बहु शास्त्रार्थः आसीत्। यदहरेव विरजेत् तदहरेव प्रव्रजेत्, गृही भूत्वा वनी भवेत् वनात् प्रव्रजेत्। ब्रह्मचर्यं परिसमाप्य गृही भवेत्, गृही भूत्वा वनी भवेत् वनात् प्रव्रजेत्। यदि वेतरथा ब्रह्मचर्यादेव प्रव्रजेत्, गृहस्थात् वा वनात् वा। तत्र एषु वैष्णवैकदेशिनः तत्र प्रत्यवस्थिताः, ईदृशी श्रुतिरेव नास्ति। तत्र वैष्णवग्रन्थेषु एव अस्य उल्लेखः वर्तते। गृहस्थस्तु यदा पश्येत्, तत्र उत्तमपक्षे यदहरेव विरजेत् तदहरेव प्रव्रजेत्। गृहस्थस्तु यदा पश्येत् बलिफलितमात्मनः, तदनन्तरं गृहस्थः यदानीम् आत्मनः बलिफलितं ये जरा इत्यादिभिः केशादीनां बलिफलितं यदानीं भवति, जरया ग्रस्तः यदानीम् आत्मानं पश्येत्, शरीरं पश्येत्, अपत्यस्यैव चापत्यं, पौत्रस्य अपत्यस्य एव च अपत्यं, पौत्रं यदानीं उत्पद्यते तस्य मुखम् अवलोक्य पौत्रस्य वनं चाथ समाश्रयेत्, वनं गच्छेत्। ग्राम्याहारं परित्यज्य वन्याहारोपयोगवान्। ग्राम्याहारं यत् ग्रामीणाः यद् भवन्ति बहु तीक्ष्णरूक्षमुदाहीनं, वन्याहारं मुन्यन्नम् उपयोगवान् उपयुज्येत। बहिरात्मनि वाप्यग्निं जुह्याद्यज्ञपरायणः। बहिः जुह्यात् आत्मनि वा आत्माग्नौ संविदग्नौ वा जुह्यात्। वत्सरे वत्सरे त्रीणि तपांसि विधिवच्चरे। त्रिः यत् पराक कृच्छ इत्यादि व्रतानां तपसां यत् वर्णनं वर्तते तेषां त्रिवर्षं कृत्वा तेषाम् आचरणं कुर्यात्। वानप्रस्थस्यापि निष्कामकर्मिणो मोक्षप्राप्तिः। वानप्रस्थापि ये ईश्वरार्पणबुद्ध्या फलाभिसन्धिरहितं ये कर्म कुर्वन्ति, तपस्यादिकम् ईक्षा इत्यादिकं, ते अपि ज्ञानवैराग्य इत्यादि पुरस्सरं वेदार्थम् अधिगत्य तात्पर्यं निश्चित्य ब्रह्मात्मैक्य ज्ञानम् अवाप्य मुक्ता भवन्ति। कुर्वन् मनस्तः शास्त्रार्थान् अकामहतया धिया सेव्यमानो व्रतस्थश्च ताः दीक्षा समाहिताः। ये वनस्थानामपि दीक्षाः सन्ति। नैतदचीर्णव्रतो धीते क्षरो व्रतः विधिवद्यस्तु चीर्णम् इत्यादि औपनिषद संस्कारात् पूर्वं ये महोपनिषद महद्व्रतम् इत्यादिकं भवन्ति स्म। इदानीं तस्य
केचित्सु एव शाखीयेषु कस्मिंश्चिदपि शाखायां तत् नोपलभ्यते, केवलं लोकरूढ्या इदानीं कलौ यत् किमपि सम्भवति तदेव क्रियते। सकामस्य तस्य ब्रह्मलोकप्राप्तिः। यथा गृहस्थः निष्कामकर्मणा मुक्तः भवति, मोक्षे अधिक्रियते, तद्वद् वनस्थः अपि निष्कामकर्मणा मुक्तः भवति, सकामकर्मणा तु तस्य ब्रह्मलोकप्राप्तिर्भवति। केवलो वीतशोकभयो बन्धो ब्रह्मलोके महीयते। केवलो धर्मनित्यश्च महाप्रस्थानमाचरन् महाप्रस्थानं भवति। ये महावीराध्वानं यद्वा भृगुपतनं वनस्थस्य कृते तत्सर्वं विहितं वर्तते। सन्यासी धर्मः काषायवसनं प्राप्य वाभ्यामादित एव वा द्वयोरेकस्य वा पश्चात् परिव्राज्यं समाचरेत्। प्राजापत्यां निरुप्येष्ट्यं सर्ववेद सदक्षिणाम्। यस्य अर्थः पठ्यते षष्ठीतमस्य दो आश्रमों के अनंतर अथवा मात्र एक ब्रह्मचर्य के ही अनंतर अथवा 3 ब्रह्मचर्य गृहस्थ एवं वानप्रस्थ आश्रम के पश्चात काषाय वस्त्र धारण कर संन्यासाश्रम ग्रहण करें। उसकी विधि इस प्रकार है। प्राजापत्यां निरूप्येष्टिं सर्ववेदस्य दक्षिणां सर्ववेदसं ददौ कश्चित् यज्ञविशेषः भवति, तस्मिन् सर्वं दीयते। नचिकेत किं कः आसीत्? उषन् ह वै वाजश्रवः सर्ववेदसं ददौ। सर्ववेदसदक्षिणां ये संपूर्णं सर्वस्वं गुरवे दद्यात्, सर्वस्वं ऋत्विजे दद्यात् इत्यादि वाक्यं शास्त्रेषु वर्तते। लब्धानुज्ञो गुरोर्वाथ कर्मश्रान्तो महाव्रती। कर्मश्रान्तः यत्र कर्मश्रान्तः तस्मात् कर्म न कुर्वन्ति यतयः पारदर्शिनः। महाव्रती मोक्षाय बद्धपरिकरः समारोप्य अग्निमान् अग्निः चतुर्थाश्रममाचरेत्। अग्नीन् स्वप्राण आरोप्य, यह अग्नीन् प्राणे अग्नीन् समारोप्य यह वर्तते अग्निमान् अग्नि समारोप्य अग्निमान् अग्निः चतुर्था अग्निमान्, यह पुरा अग्निमान् साग्निकः आसीत्, स अग्नि स्वप्राणे समाश्रयेत् समारोप्य चतुर्थाश्रमे निवसेत्। तत्र समारोप्य अग्निमान् वेदशाखा भेदेन भिन्ना भिन्ना व्यवस्था वर्तते। कौशितकी इत्यादिषु पुत्राय अग्निः दीयते। पुत्राय ज्येष्ठपुत्राय अग्नि उपस्कराणि और संपूर्णं यावदायुः अग्निहोत्रं होष्यति इति व्रतं ग्राहयित्वा स्वयं विरक्त स्वयं अन्त्याश्रमे प्रविशति। क्वचित् अथाग्नीन् समारोपति भूस्वा तत्र अग्नीन् आजिघ्र्य अग्नेः सन्यासी दीक्षा काले अग्नेः सर्वस्वं जिघ्र्यते अग्निसूक्तेन। तत्र गार्हपत्य दक्षिणाग्नि और किम् आहवनीय इत्यादीनां सुप्राणेषु एव समारोपः क्रियते। विमुक्तः सर्वदोषेभ्यः विरक्तो विषयेषु च उच्चावचां विचिनमश्च गतिमस्यान्तरात्मनः अन्वीक्षमाणः सूक्ष्मं च परमात्मानमात्मना प्रसंख्यानपरो नित्यं। प्रसंख्यानं ये चिंतनादिपरः, प्रसंख्या परिसंचक्षित नित्यं वेदान्तज्ञानतत्परः समाधिस्थश्च सततम् उग्रव्रतपरोऽपि वा। यदि प्रसंख्याने अविद्वान् कश्चित् स्यात्, वेदान्तज्ञाने अनधिकृतः स समाहित योगादि अनुष्ठानेन समाधिस्था भूयात्। यद्वा पराक कृच्छ चांद्रायण इत्यादि व्रतपरायणः स्यात्। वास्येकं तक्षतो बाहुं चंदने नैकमुक्षतः विद्वेषमनुरागं वा द्वयोरप्यविचिन्तयन्। ईदृशः समदृश्वानः स्यात्
यदि कश्चित् एकं बाहुं छिन्द्यात् अपरं चन्दनेन चन्दनस्य चर्जनं कुर्यात् यः बाहुं छिन्दन्ति तस्य प्रति रोषः न स्यात् यः चन्दनेन विलेपयति तस्य विषये रागः न स्यात् न तु रागं कुर्यात् न तु अनुरागः कुर्यात् किं पुत्रं किमभद्रं वा द्वैतस्य वस्तुनः कियत् गुणदोष दृशिर्दोषः गुणस्तु भयवर्जनं किं भद्रं किमभद्रं वा द्वैतस्य वस्तुनः कियत् वायुभूतः खवत्स्वस्थः उर्वी स्थिरमना मुनिः वारिवच्चार्दचेतासु शुचिर्ज्वलनवत् सदा गाङ्गो हृद अक्षोभ्यः शून्याकार समाकृतिः धियालोचित सर्वार्थो धिया त्यक्त परिग्रह धिया स्वीकृत सत्शास्त्रो धिया तृप्त स्वशुद्धया कथम भूयात् वायु सदृशः और सर्वव्यापी भूयात् खवत् स्वस्था ख आकाशवत् स्वस्थः स्वमहिम्नि क्वापि न्यूनातिरेकवर्जितः स्वमहिम्नि स्थितः उर्वी स्थिरमना मुनि यथा पृथ्वी स्थिरः भवति तद्वत् तस्य मुनिः उर्वी पृथ्वी सदृशः दृढ़संकल्पः स्यात् वरिवत् चार्द्रचेतात् जल सदृशः तस्य चित्तं विद्रुतं स्यात् प्राणिनां दुःखकातरः वा स्यात् शुचिर्ज्वलनवत् सदा आकाश अग्निवत् सह सदैव शुद्धः स्यात् अक्षोभ्यः यथा गांगम हृदं भवति अक्षोभ्यः गंभीरः शून्यागार समाकृति शून्यागारे यथा शून्य अंतःशून्यं बहिःशून्यं शून्यकुंभ इवांबरे शून्यागार समाकृतिः नाम सर्वत्र मिथ्या बुद्धिमान भूत्वा किमपि सत्वम् अनवलोकयन् तादृश शून्यागार समाकृति अस्य अर्थः अनुवादकेन किं कृतः शून्यागारः बुद्धि से वायु जल के समान आवत है बुद्धि से संसार के असार सप्तषष्टि के समान गंगा के हृदय के समान अक्षोभ्य क्षोभरहितः शून्यागार के समान शांत रहे शून्यागार समा आकृतिः तस्य आकारः शान्तः भूयात् यथा शून्यागारः शून्यभवनं भवति तत्र किमपि कोलाहलादिकं न भवति तद्वत् वृत्तिविसर्जन द्वारा तिष्ठेत धियालोचित सर्वार्थो बुद्धिपूर्वकं सर्वशास्त्रार्थम् आलोचयेत् धिया त्यक्त परिग्रह अत्र परिग्रहस्य त्यागः नास्ति बुद्ध्या परिग्रहं त्यजेत ऐषणायाः परित्यागः कुर्यात् धिया स्वीकृत सत्शास्त्राणि उपनिषदादीनां बुद्धिपूर्वकं तस्य स्वीकारः बुद्धौ स्थापयेत् धिया तृप्तः सुशुद्धया धिया नित्यतृप्तः तिष्ठेत् दत्त सर्वाभयो योगी अभयं सर्वभूतेभ्यो सर्वं मत्तः प्रवर्तते इति संन्यासकाले प्रतिज्ञा भवति तादृशः भूत्वा सर्वैर्दत्ता भयस्तदा अभयं सर्वभूतेभ्यो दत्त्वा यो विचरेत् मुनिः न कदाचित् सर्वभूतेभ्यः भयम् असौ प्राप्नुयात् असौ भयमवाप्नुयात् यः सर्वेषां प्राणिनाम् अभयं दत्तवान् सः केनापि प्राणिना तस्य भयं न प्राप्नोति दत्त सर्वाभयो योगी सर्वैर्दत्ता अभयस्तदा सर्वेभ्यः अभयं दत्त्वा सर्वेभ्यः यः अभयं प्राप्तवान् सर्वेभ्यः स्वाध्यायाद् योगमासीनो स्वाध्यायं कुर्यात् तत्र स्वाध्यायः ग्रन्थानाम् अवलोकनं वा स्यात् यद्वा स्वाध्यायात् प्रणवादीनां गायत्र्यादि पवित्राणां मंत्राणां
जपः स्वाध्याये इति पदे निर्दिश्यते। स्वाध्यायात् योगमासीनः, स्वाध्यायात् योगं कुर्यात्, योगात् स्वाध्यायम् आश्रयेत्, योगात् खिन्नः स्वाध्यायं कुर्यात्। अब्रुवन् केनचित् किञ्चित्, केनापि किमपि न ब्रूयात्, प्राप्ते काले अभिब्रुवन्, अब्रुवन्, अविब्रुवन्। अस्य अर्थः किमस्ति? विब्रुवन्, बोलने की आवश्यकता हो तो भी न बोले। समस्तेषु भूतेषु मातृवत् पितृवत् तथा, यथा पितरः स्निग्धा माता भवति, पिता पालकः भवति, तद्वत् सर्वभूतेषु समानतया तिष्ठेत्। यथा माता पिता सर्वेषु पुत्रेषु पुत्रीषु वा समत्वं बुद्धिः भवति पित्रोः, तद्वत् तिष्ठेत् सर्वेषु भूतेषु। आत्मज्योतिरात्मरतिः प्रसीदन् आत्मनि स्वयम्, आत्मज्योतिः, आत्मरतिः, आत्मक्रीडः, आत्ममिथुनः एवं सदैव प्रसन्नः तिष्ठेत्। प्रज्ञा प्रासादमारूढो विमुक्तः सर्वतो जनैः, प्रज्ञारूपी प्रासादं यः आरूढः भूमिष्ठानिव शैलस्थः पश्यन् सर्वान् अवस्थितान्। तो यह प्रासादमारूढः यथा अधस्तान् जनान् अवलोकयति, तद्वत् प्रज्ञारूपी प्रासादम् आरुह्य सर्वतः जने भूमिष्ठानिव शैलस्थः पश्यन् सर्वान् अवस्थितान् एवं भूयात्। कैचिन् मूक इति प्रोक्तः, कैचित् धीर इति ईप्सितः, कैचित् कः स्विद् इति प्रोक्तः, कैचित् घोर इति ईरितः। तो जनेभ्यः जनाः मत्कृते किं कथयन्ति इति उपेक्षयन्। यदि न ब्रूते जानन्नपि न ब्रूते तो असौ मूकः। यदि कैश्चित् धीरः, असौ धीरः, बहुभिः खिद्यमानः अपि न विचलितः, न प्रचलति। कैश्चित् कः स्विद् इति प्रोक्तः, असौ कः, कश्चित् घोरः इति घोरस्वभाववान् इत्यादिवत् जनेभ्यः आक्षेप्यमानः अपि किमपि न ब्रूयात्। उपेक्षा करुणा मैत्री मुदिता लिंगिता सदा। उपेक्षा पापवत्सु, करुणा करुणा मैत्री, करुणा मैत्री पुण्यवत्सु, करुणा मुदिता पुण्यवत्सु मुदिता एवं उपेक्षा करुणा मैत्री मुदिता उपेक्षा भावनातः भावनाभिः चित्त प्रसादनं कुर्यात्। आलंगितः सदा विवेकबोध संतोषेण नित्यं परिजनैर्वृतः। ये गृहस्थादयः परिजनैः प्रवृत्ताः भवन्ति, तद् विवेकबोध संतोष इत्यादिभिः परिजनैः सदैव परिवृतः स्यात्। भैक्षासि भिक्षाटनं कुर्यात्, तुष्टिसम्पूर्णः तेन परितुष्यमानः, भिक्षामृतेन परितुष्यमानः, धर्मैर् इति गुणैर्युतः। केवलं भिक्षामात्रं नौपजीवेत, केवलम् एतावता ये गुणाः सन्ति तादृशाः भूत्वा भिक्षा अवश्यमेव कुर्यात् इत्येव अस्य अभिप्रायः। तुष्टिसम्पूर्णः धर्मैर्दृग्गुणैर्युतः, प्रदीप इव शान्तार्चिः। यथा यस्य प्रदीपः शान्तः भवति, लिङ्गते सोपमा स्मृता। शान्तार्चिः परिव्राट् ध्यानमास्थितः, ध्याने स्थितः, देहसंस्कारनाशेन वैष्णवं प्रयते। देहसंस्कारनाशः देहस्य आरम्भकः यद्भवति, तेषां संस्काराणां नाशः यद्वा देहाभिमाननाशेन। यद् देहाभिमान अहं देह इति यत् अभिमानं भवति, तं विहाय वैष्णवं परमं पदं श्रयते, प्राप्नोति। आध्यायार्थनिगमनम् इति वर्णाश्रमा ये ते तुल्यवैशेषिकैर्युताः, धर्मास्ते लेशतः प्रोक्ता किं भूय श्रोतुमिच्छति। संक्षेपेण एतेषां धर्माणां वर्णनं कृतम्। ओम जातः पंचदशोऽध्यायः समाप्तः। ओम ओम हरिः ओम विष्णुं वहस्वतिकिरीटाङ्गदवलययुगा कल्पहारोदराङ्घ्रिं श्रोणी वक्षो सुभूषा मणिमकुटमः कुण्डलामण्डिताङ्गं हस्तोद्यतशङ्खचक्राम्बुजगदमलं पीतकौशेयवासो
विद्युद्भासमानं दिनकरसदृशं पद्मसंस्थं नमामि। ये नित्य अद्य तस्य स्वाध्यायः न भविष्यति किम्? तथा नेत्रस्य नित्यकर्मानुष्ठानस्य श्वः भविष्यति। हाँ जी सर, नमस्कार। नमस्कार, कहिए। बस बढ़िया है, कृपा है, आप सुनाओ। क्या चल रहा है? ठीक है। बस चल रहा है, सब चल रहा है आपकी दया से, कृपा से। चल रहा है। ठीक। हाँ जी, हाँ जी, ठीक। नमस्कार। नमस्कार।